श्रीगोपालशतनाम स्तोत्रम्। श्रीविष्णवे नमः। ॐ गोपालो गोपतिर्गोप्ता गोविन्दो गोकुलप्रियः गम्भीरो गगनो गोपी प्राणभृत् प्राणधारक पतितानन्दनो नन्दी नन्दीसः कंससूदनः नारायणो नरत्राता नरकारणोतारकः नवनीतप्रियो नेता नवीनघनसुन्दरः नवबालकवात्सल्यो ललितानन्दतत्परः पुरुषार्थप्रदः प्रेम प्रवीणः परमाकृतिः करुणः करुणानाथ कैवल्यसुखदायकः कदम्बकुसुमावेशी कदम्बवनमन्दिरः कादम्बी विमदामोद घोरुल्लोचनपङ्कजः कामी कान्तकलानन्दी कान्तः कामनिधिः कविः कौमुदकी गदापाणिः कवीन्द्रो गतिमान् हरः कमलेशः कलानाथः कैवल्यः शुकसागरः केशवः केशिहा केशः कलिकल्मषनाशनः कृपालुः करुणासेवी कृपोन्मीलितलोचनः स्वच्छन्दः सुन्दरः सुन्दरः सुरवृन्दनिषेवितः सर्वज्ञः सर्वदोदाता सर्वपापविनाशनः सर्वाह्लादकरः सर्वः सर्ववेदविदां प्रभुः वेदान्तवेद्यो वेदात्मा वेदप्राणकरो विभुः विश्वात्मा विश्वप्राणदो विश्ववन्दितः विश्वेशः शमनस्त्राता विश्वेश्वरसुखप्रदः विश्वदो विश्वहारी च पूरकः करुणानिधिः धनेशो धनदो धन्वी धीरो धीरजनप्रियः धराशुकप्रदो धाता दुर्धरान्तकरोधरः रमानाथो रमानन्दो रसज्ञो हृदयास्पदः रसिको राशदो राशि राशानन्दकरो रसः राधिका राधितो राधा प्राणेशः प्रेमसागर नाम्ना शतं समासेन तव स्नेहात् प्रकाशितम्। ॐ गोपालो गोपतिर्गोप्ता गोविन्दो गोकुलप्रियः गम्भीरो गगनो गोपी प्राणभृत् प्राणधारक पतितानन्दनो नन्दी नन्दीसः कंससूदनः नारायणो नरत्राता नरकारणोतारकः नवनीतप्रियो नेता नवीनघनसुन्दरः नवबालकवात्सल्यो ललितानन्दतत्परः पुरुषार्थप्रदः प्रेम प्रवीणः परमाकृतिः करुणः करुणानाथ कैवल्यसुखदायकः कदम्बकुसुमावेशी कदम्बवनमन्दिरः कादम्बी विमदामोद घोरुल्लोचनपङ्कजः कामी कान्तकलानन्दी कान्तः कामनिधिः कविः कौमुदकी गदापाणिः कवीन्द्रो गतिमान् हरः कमलेशः कलानाथः कैवल्यः शुकसागरः केशवः केशिहा केशः कलिकल्मषनाशनः कृपालुः करुणासेवी
कृपोन्मीलितलोचनः स्वच्छन्दः सुन्दरः सुन्दः सुरवृन्दनिषेवितः सर्वज्ञः सर्वदोदाता सर्वपापविनाशनः सर्वाह्लादकरः सर्वः सर्ववेदविदां प्रभुः वेदान्तवेद्यो वेदात्मा वेदप्राणकरो विभुः विश्वात्मा विश्वप्राणदो विश्ववन्दितः विश्वेशः शमनस्त्राता विश्वेश्वरसुखप्रदः विश्वदो विश्वहारी च पूरकः करुणानिधिः धनेशो धनदो धन्वी धीरो धीरजनप्रियः धरासुखप्रदो धाता दुर्धरान्तकरोधरः रमानाथो रमानन्दो रसज्ञो हृदयास्पदः रसिको रासदो राशि रासानन्दकरो रसः राधिका राधितो राधा प्राणेशः प्रेमसागर नाम्ना शतं समासेन तौ स्नेहात् प्रकाशितम् ॐ गोपालो गोपतिर्गोप्ता गोविन्दो गोकुलप्रियः गम्भीरो गगनो गोपी प्राणभृत्प्राणधारक पतितानन्दनो नन्दी नन्दीशः कंससूदनः नारायणो नरत्राता नरकारणोतारकः नवनीतप्रियो नेता नवीनघनसुन्दरः नवबालकवात्सल्यो ललितानन्दतत्परः पुरुषार्थप्रदः प्रेम प्रवीणः परमाकृतिः करुणः करुणानाथः कैवल्यसुखदायकः कदम्बकुसुमावेशी कदम्बवनमन्दिरः कादम्बी विमदामोद घोरुल्लोचनपङ्कजः कामी कान्तकलानन्दी कान्तः कामनिधिः कविः कौमुदकी गदापाणिः कवीन्द्रो गतिमान् हरः कमलेशः कलानाथः कैवल्यः सुखसागरः केशवः केशिहा केशः कलिकल्मषनाशनः कृपालुः करुणासेवी कृपोन्मीलितलोचनः स्वच्छन्दः सुन्दरः सुन्दः सुरवृन्दनिषेवितः सर्वज्ञः सर्वदोदाता सर्वपापविनाशनः सर्वाह्लादकरः सर्वः सर्ववेदविदां प्रभुः वेदान्तवेद्यो वेदात्मा वेदप्राणकरो विभुः विश्वात्मा विश्वप्राणदो विश्ववन्दितः विश्वेशः शमनस्त्राता विश्वेश्वरसुखप्रदः विश्वदो विश्वहारी च पूरकः करुणानिधिः धनेशो धनदो धन्वी धीरो धीरजनप्रियः धरासुखप्रदो धाता दुर्धरान्तकरोधरः रमानाथो रमानन्दो रसज्ञो हृदयास्पदः रसिको रासदो राशि रासानन्दकरो रसः राधिका राधितो राधा प्राणेशः प्रेमसागर नाम्ना शतं समासेन तौ स्नेहात् प्रकाशितम् ॐ गोपालो गोपतिर्गोप्ता गोविन्दो गोकुलप्रियः गम्भीरो गगनो गोपी प्राणभृत्प्राणधारक
पतितानन्दनो नन्दी नन्दीसः कंससूदनः नारायणो नरत्राता नरकारणोतारकः नवनीतप्रियो नेता नवीनघनसुन्दरः नवबालकवात्सल्यो ललितानन्दतत्परः पुरुषार्थप्रदः प्रेम प्रवीणः परमाकृतिः करुणः करुणानाथः कैवल्यसुखदायकः कदम्बकुसुमावेशी कदम्बवनमन्दिरः कादम्बी विमदामोद घोरुल्लोचनपङ्कजः कामी कान्तकलानन्दी कान्तः कामनिधिः कविः कौमुदकी गदापाणिः कवीन्द्रो गतिमान् हरः कमलेशः कलानाथः कैवल्यः शुकसागरः केशवः केशिहा केशः कलिकल्मषनाशनः कृपालुः करुणासेवी कृपोन्मीलितलोचनः स्वच्छन्दः सुन्दरः सुन्दरः सुरवृन्दनिषेवितः सर्वज्ञः सर्वदोदाता सर्वपापविनाशनः सर्वाह्लादकरः सर्वः सर्ववेदविदां प्रभुः वेदान्तवेद्यो वेदात्मा वेदप्राणकरो विभुः विश्वात्मा विश्वविद्विश्व प्राणदो विश्ववन्दितः विश्वेशः शमनस्त्राता विश्वेश्वरसुखप्रदः विश्वदो विश्वहारी च पूरकः करुणानिधिः धनेशो धनदो धन्वी धीरो धीरजनप्रियः धराशुकप्रदो धाता दुर्धरान्तकरोधरः रमानाथो रमानन्दो रसज्ञो हृदयास्पदः रसिको राशदो राशि राशानन्दकरो रसः राधिका राधितो राधा प्राणेशः प्रेमसागर नाम्ना शतं समासेन तव स्नेहात् प्रकाशितम् ॐ गोपालो गोपतिर्गोप्ता गोविन्दो गोकुलप्रियः गम्भीरो गगनो गोपी प्राणभृत्प्राणधारक पतितानन्दनो नन्दी नन्दीसः कंससूदनः नारायणो नरत्राता नरकारणोतारकः नवनीतप्रियो नेता नवीनघनसुन्दरः नवबालकवात्सल्यो ललितानन्दतत्परः पुरुषार्थप्रदः प्रेम प्रवीणः परमाकृतिः करुणः करुणानाथः कैवल्यसुखदायकः कदम्बकुसुमावेशी कदम्बवनमन्दिरः कादम्बी विमदामोद घोरुल्लोचनपङ्कजः कामी कान्तकलानन्दी कान्तः कामनिधिः कविः कौमुदकी गदापाणिः कवीन्द्रो गतिमान् हरः कमलेशः कलानाथः कैवल्यः शुकसागरः केशवः केशिहा केशः कलिकल्मषनाशनः कृपालुः करुणासेवी कृपोन्मीलितलोचनः स्वच्छन्दः सुन्दरः सुन्दरः सुरवृन्दनिषेवितः सर्वज्ञः सर्वदोदाता सर्वपापविनाशनः सर्वाह्लादकरः सर्वः
सर्ववेदविदां प्रभुः वेदान्तवेद्यो वेदात्मा वेदप्राणकरो विभुः विश्वात्मा विश्वविद्विश्वप्राणदो विश्ववन्दितः विश्वेशः शमनस्त्राता विश्वेश्वरसुखप्रदः विश्वदो विश्वहारी च पूरकः करुणानिधिः धनेशो धनदो धन्वी धीरो धीरजनप्रियः धराशुकप्रदो धाता दुर्धरान्तकरोधरः रमानाथो रमानन्दो रसज्ञो हृदयास्पदः रसिको राशदो राशि राशानन्दकरो रसः राधिका राधितो राधा प्राणेशः प्रेमसागर नाम्ना शतं समासेन तौ स्नेहात् प्रकाशितम् ॐ गोपालो गोपतिर्गोप्ता गोविन्दो गोकुलप्रियः गम्भीरो गगनो गोपी प्राणभृत्प्राणधारक पतितानन्दनो नन्दी नन्दीसः कंससूदनः नारायणो नरत्राता नरकारणोतारकः नवनीतप्रियो नेता नवीनघनसुन्दरः नवबालकवात्सल्यो ललितानन्दतत्परः पुरुषार्थप्रदः प्रेम प्रवीणः परमाकृतिः करुणः करुणानाथः कैवल्यसुखदायकः कदम्बकुसुमावेशी कदम्बवनमन्दिरः कादम्बी विमदामोद घोरुल्लोचनपङ्कजः कामी कान्तकलानन्दी कान्तः कामनिधि कविः कौमुदकी गदापाणिः कवीन्द्रो गतिमान् हरः कमलेशः कलानाथः कैवल्यः सुखसागरः केशवः केशिहा केशः कलिकल्मषनाशनः कृपालुः करुणासेवी कृपोन्मीलितलोचनः स्वच्छन्दः सुन्दरः सुन्दरः सुरवृन्दनिषेवितः सर्वज्ञः सर्वदोदाता सर्वपापविनाशनः सर्वाह्लादकरः सर्वः सर्ववेदविदां प्रभुः वेदान्तवेद्यो वेदात्मा वेदप्राणकरो विभुः विश्वात्मा विश्वविद्विश्वप्राणदो विश्ववन्दितः विश्वेशः शमनस्त्राता विश्वेश्वरसुखप्रदः विश्वदो विश्वहारी च पूरकः करुणानिधिः धनेशो धनदो धन्वी धीरो धीरजनप्रियः धराशुकप्रदो धाता दुर्धरान्तकरोधरः रमानाथो रमानन्दो रसज्ञो हृदयास्पदः रसिको राशदो राशि राशानन्दकरो रसः राधिका राधितो राधा प्राणेशः प्रेमसागर नाम्ना शतं समासेन तौ स्नेहात् प्रकाशितम् ॐ गोपालो गोपतिर्गोप्ता गोविन्दो गोकुलप्रियः गम्भीरो गगनो गोपी प्राणभृत्प्राणधारक पतितानन्दनो नन्दी नन्दीसः कंससूदनः नारायणो नरत्राता नरकारणोतारकः नवनीतप्रियो नेता नवीनघनसुन्दरः
नवबालकवात्सल्यो ललितानन्दतत्परः पुरुषार्थप्रदः प्रेम प्रवीणः परमाकृतिः करुणः करुणानाथः कैवल्यसुखदायकः कदम्बकुसुमावेशी कदम्बवनमन्दिरः कादम्बीबिमदामोद घोरुल्लोचनपङ्कजः कामी कान्तकलानन्दी कान्तः कामनिधिः कविः कौमुदकी गदापाणिः कवीन्द्रो गतिमान् हरः कमलेशः कलानाथः कैवल्यः सुखसागरः केशवः केशिहा केशः कलिकल्मषनाशनः कृपालुः करुणासेवी कृपोन्मीलितलोचनः स्वच्छन्दः सुन्दरः सुन्दरः सुरवृन्दनिसेवितः सर्वज्ञः सर्वदोदाता सर्वपापविनाशनः सर्वाह्लादकरः सर्वः सर्ववेदविदां प्रभुः वेदान्तवेद्यो वेदात्मा वेदप्राणकरो विभुः विश्वात्मा विश्वप्राणदो विश्ववन्दितः विश्वेशः शमनस्त्राता विश्वेश्वरसुखप्रदः विश्वदो विश्वहारी च पूरकः करुणानिधिः धनेशो धनदो धन्वी धीरो धीरजनप्रियः धरासुखप्रदो धाता दुर्धरान्तकरोधरः रमानाथो रमानन्दो रसज्ञो हृदयास्पदः रसिको रासदो राशि रासानन्दकरो रसः राधिका राधितो राधा प्राणेशः प्रेमसागर नाम्ना शतं समासेन तव स्नेहात् प्रकाशितम्।